ॐ नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च। पञ्चमहायज्ञानां प्रकल्पः प्रचलति। अद्य पितृयज्ञः द्वितीयः पितृयज्ञः। पंचमहायज्ञानां मध्ये पितृयज्ञस्य सम्पादनं गृहस्थानां कृते आवश्यकं भवति। अत्र विशेषेण अनुष्ठेयविषयः वर्तते यत् पितृयज्ञस्य सम्पादनं। पितृयज्ञस्य सम्पादनं कार्यं किमस्ति तत्र ब्रूते पितृयज्ञस्तु तर्पणं पितृयज्ञः। तर्पणं नाम प्रीणनं तोषणम् अयं भावः। पितृशब्दः तो मृतकस्य कृते वर्तते। ये हि अस्माकं वंशजाः मृताः तेषां कृते अस्ति। पितृयज्ञस्तु तर्पणं, परन्तु अस्मिन्नेव प्रसंगे एकः श्लोकः वर्तते। जीविते वाक्यकरणात् क्षयाहे भूरिभोजनात् गायायां पिंडदानाच्च त्रिभिः पुत्रस्य पुत्रता। पुत्रस्य पुत्रता कथं सिद्ध्यति? जीविते वाक्यकरणात्। यदा पिता जीवति तस्मिन् काले जीविते समये तस्य वाक्यस्य अनुपालनं यद्यद् वदति तस्य पालनम् अवश्यमेव पुत्रेण कर्तव्यम्। जीविते वाक्यकरणात्। पुनश्च दिवंगते सति मृते सति क्षयाहे भूरिभोजनात्। ब्राह्मणानां भोजनं मृतकस्य तिथौ ब्राह्मणानां सिद्धानां संध्यात्रयपूतानां विशिष्टानां भोजनं क्षयाहे भूरिभोजनात्। गायायां पिंडदानाच्च। पुनश्च गया मध्ये गत्वा गयाश्राद्धस्य महत्त्वं वर्तते। तत्र गत्वा पिंडदानं कर्तव्यम्। त्रिभिः प्रकारैः पुत्रस्य पुत्रता सिद्ध्यति। परन्तु धर्मशास्त्रकारस्य मते पितृयज्ञस्तु तर्पणं प्रीणनं तोषणं येन तृप्तिर्भवेत्। पितृयज्ञस्तु तर्पणम्। अत्र तर्पणम् इत्युक्ते किम्? नित्यतर्पणं भवति। यथा दैवतर्पणं प्रतिदिनं क्रियते, सूर्याय अर्घ्यं समर्प्यते, तद्वदेव पितृपितामहादीनां कृते तो नित्यं श्राद्धं कुर्यात्। पितृयज्ञस्तु तर्पणम्। अत्र विशेषेण विवेचनीयं वर्तते पितृयज्ञस्य स्वरूपं नित्यश्राद्धात् प्रारभ्य नित्यं श्राद्धम् एकोदिष्टं पार्वणं तीर्थश्राद्धं
गलच्छाया योगे अन्यस्मिन् योगे च पितॄणां तर्पणं श्राद्धं विशेषेण कर्तव्यं भवति। पुत्रस्य दायित्वं वर्तते यत् पितृयज्ञस्य परिपालनम् अवश्यमेव कर्तव्यम्। तस्मात् पितृयज्ञस्य प्रामुख्येन यत् उक्तं यत् एकोदिष्टं पार्वणं तीर्थश्राद्धं तथा च विशिष्टे योगे यथा गलच्छाया योगः, विशिष्टे योगे पुनश्च श्राद्धम्। अनेन प्रकारेण दिवंगतस्य तृप्तिर्भवति। पितृभ्यः स्वधा। तस्मात् यजुर्वेदे एकः मन्त्रः वर्तते, पितृभ्यः स्वधायिभ्यः स्वधा नमः, पितामहेभ्यः स्वधायिभ्यः स्वधा नमः, प्रपितामहेभ्यः स्वधायिभ्यः स्वधा नमः। स्वधा स्वधा स्वधा। स्वधा वै पितॄणाम् अन्नं तृप्तिकरं वर्तते, तृप्तिकरं पदं। स्वधाकारेण पितॄणां भोजनप्राप्तिर्भवति। तस्मात् अत्र विशेषेण ज्ञातव्यं वर्तते, पितृकर्म सदा अपशव्येन पुनश्च दक्षिणाभिमुखेन भवति। दक्षिणस्यां दिशि पितॄणां स्थानं वर्तते। तस्मात् अनेके मंत्राः सन्ति, यथा आच्याजान दक्षिणतो निखद्येमं यज्ञमभिगृणीत विश्वे। गरुड़पुराणे वंश विस्तार विषये एकः श्लोकः वर्तते, ऐष्टव्याः बहवः पुत्राः यदि एकोऽपि गयां व्रजेत् गौरीं विवाहयेत् कन्यां नीलं वा वृषमुत्सृजेत्। विशोत्सर्ग श्राद्धस्य विषये अत्र प्रोक्तं। बहवः पुत्राः यदि भवन्ति तर्हि तेषु एकः अपि यदि गयां गत्वा पिण्डदानेन तर्पयति तर्हि पितरः प्रसन्नाः जायन्ते। तस्मात् पितॄणां प्रीत्यर्थं तु यज्ञस्य पितृयज्ञस्य सम्पादनम् आवश्यकं वर्तते। पुनश्च पितरः तो उत्तमाः मध्यमाः अधमाश्च प्रकारत्रयेण विभक्ताः विद्यन्ते। पुनश्च पितृयज्ञ विषये कुशोपरि पिंडदानं दीयते। कुशोपरि अंगारभ्रमणपूर्वकं कुशोपरि पिंडदानस्य व्यवस्था अस्ति। अग्निदग्धाश्च ये जीवाः येऽप्यदग्धा कुले मम ते पिबन्तु मया दत्तं वस्त्रनिष्पीडनोदकम्। स्नानं कृत्वा वस्त्रस्य निष्पीडनं क्रियते, तेनापि पितॄणां कल्याणं जायते। पितॄणाम् उत्पत्ति विषये सामान्येन जिज्ञासा भवति। दिवंगताः ये सन्ति ते एव पितरः, परन्तु धर्मशास्त्रे अस्य रहस्यम् उद्घाटितं मनुस्मृतौ। यक्षरक्षः पिशाचांश्च गन्धर्वाप्सरसोऽसुरान् नागान् सर्पान् सुपर्णांश्च पितॄणां च पृथग्गणान्। पुनश्च मनोः ये मरीच्यादयः
पुत्राः सन्ति तेषां पुत्राः पितरः इति समाख्याताः। मनोर्हैरण्यगर्भस्य ये मरीच्यादयः सुताः तेषां ऋषीणां सर्वेषां पुत्राः पितृगणाः स्मृताः। ते पितृगण दिव्यपितरः पितरः ते सन्ति। पुनश्च विराट्सुताः सोमसदः साध्यानां पितरः स्मृताः। अग्निस्वात्ताश्च देवानां मारीचालोकविश्रुताः। दैत्यदानवजक्षाणां गन्धर्वोरगरक्षसां सुपर्णकिन्नराणां च स्मृता बर्हिषदोत्रिजाः। सोमपानां विप्राणां क्षत्रियाणां हविर्भुजः वैश्यानाम् आज्यपानां शूद्राणां च सुकालिनः। सोमपास्तु कवेः पुत्राः हविष्मन्तो अंगिरस्मृतसुताः। पुलस्तस्याज्यपाः पुत्राः वसिष्ठस्य सुकालिनः। अग्निदग्धानग्निदग्धा काव्यान् बर्हिषदस्तथा अग्निस्वातांश्च सौम्यांश्च विप्राणामेव निर्दिशेत्। अनेन प्रकारेण पितॄणां कोटयः विद्यन्ते। अत्र भवति सामान्य जिज्ञासा इमे पितरः केन केन उपायेन कथं तृप्ताः कथं प्रसन्नाः भवन्ति। यतो हि अग्निस्वात्ताः हुतेस्तृप्ताः सोमपास्तुतिभिस्तथा। केचन पितरः सन्ति येषां स्तुतिमात्रेण एव प्रार्थनया एव तुष्टिर्जायते। पिण्डैर्बर्हिषदः प्रीताः प्रेतास्तु द्विजभोजने। तस्मात् प्रेतः इत्युक्ते श्राद्धे विशेषेण द्वादशाहे एकादशाहे च तावत् तु एकादशाहे विशेषेण तु प्रेतः एव भवन्ति। तस्मात् प्रेतत्वविमुक्तये बहूनां विप्राणां संध्यात्रयपूतानां ब्राह्मणानां भोजनं तत्र क्रियते। तस्मात् प्रेतास्तु द्विजभोजने ऋषिभ्यः पितरो जाताः पितृभ्यो देवमानवाः देवेभ्यस्तु जगत्सर्वं चरमस्थानानुपूर्वशः। अनेन प्रकारेण पितॄणां विषये तु कथानकाः प्राप्यन्ते। तस्मात् श्रौतमध्ये स्मार्तमध्ये लोके च पितॄणां विषये तो आख्यायिका श्रूयते। विशिष्य अमावास्यायामेव पिण्डपितृयज्ञः इति श्रौते याज्ञिकानां विषयः वर्तते। सोमो राजा यः नभसि दृश्यते स देवानाम् अन्नम् उक्तं यमादित्या अंशुम् आप्यायन्ति। अयं भावः अमायां पिण्डपितृयज्ञः। तस्मात् क्षीणे ददाति तथेभ्यो असमदं करोति अथ यद अक्षीणे दद्यात् समदमः कुर्यात्। अर्थात यावत् चन्द्रः क्षीणो न भवति तावन्न दीयते। तस्मात् अमायामेव पिण्डपितृयज्ञः। स वा अपराह्ने ददाति। अत्र विशेषेण पिण्डपितृयज्ञ मध्ये समयस्य परिपालनम् अपि आवश्यकं भवति। यत् स वा अपराह्ने ददाति। पूर्वाह्ने वै देवानां मध्यन्दिनो मनुष्याणाम् अपराह्नः पितॄणां। तस्मात् अपराह्ने ददाति।
पुनश्च पिंडदानानन्तरम् अत्र पितरो मादयध्वम् अस्य मंत्रस्य जपः। अनेन प्रकारेण पितॄणां प्रीति विषये अनेके विषयाः अत्र कथिताः। पितृकर्म विषये तो दिक्परिपालनं प्रामुख्येन दक्षिणस्यां दिशि भवति। बर्हिषतः पितरः इत्युक्ते किं? कुशेषु उपविष्टाः पितरः, कुशेषु एव पिण्डदानं, यस्य कुशस्य कुशानां वा मूलस्य छेदनं क्रियते तदुपरि पिण्डदानं भवति। पुनश्च पिण्डोपरि पिण्डदान मध्येपि यत् पिण्डदानं केन तो तण्डुलेन अथवा यवमयेन चूर्णेन पिण्डदानस्य व्यवस्था भवति। पुनश्च ओदनेनापि ओदन निर्माणपूर्वकं तस्य पिण्डदानं दीयते। पिण्डदानम् आवश्यकं तत्र कथितम् अस्ति। पंचद महायज्ञानां मध्ये पिण्डपितृयज्ञस्य सम्पादनम् अवश्यमेव कर्तव्यं भवति। नित्यश्राद्धं वर्तते। यथा स्नानं नित्यम् अस्ति, भोजनं नित्यं वर्तते, स्वाध्यायः नित्यः अस्ति, तद्वदेव पितृयज्ञो अपि नित्यः वर्तते। तस्मात् सर्वात्मना पिण्डपितृयज्ञस्य अनुष्ठानम् अवश्यमेव कर्तव्यम्। तत्र तो पुरुषत्रयस्य मन्ये मृतस्य पितुः, पितामहस्य, प्रपितामहस्य च तद्वदेव तो मातुः यदि चेत् मृता, पितामह्याः, प्रपितामह्याः। अनेन प्रकारेण पुनश्च मातामहस्य, प्रमातामहस्य, वृद्धप्रमातामहस्य अनेन प्रकारेण तो तर्पणस्य व्यवस्था वर्तते, पिण्डदानस्य व्यवस्था वर्तते। यदि चेत् पिण्डदाने तद्दिने वा द्रव्यलाभः न भवति, द्रव्यस्य प्राप्तिर्न जायते, तर्हि येन केनापि द्रव्येण अवश्यमेव क्रियायाः सम्पादनं कर्तव्यम्। धर्मशास्त्रकारस्य आग्रहः वर्तते यत् कस्यामपि अवस्थायां क्रियायाः लोपः नैव विधेयः, क्रियायाः सम्पादनम् अवश्यमेव कर्तव्यम्। कामं फलं प्राप्यते, जलं प्राप्यते, यत्किमपि प्राप्यते लभ्यते श्रद्धया तेनैव द्रव्येण श्राद्धस्य सम्पादनं कर्तव्यमेव। तस्मात् पिण्डपितृयज्ञ मध्ये विशेषेण तो स्वधा शब्दस्य उच्चारणं कर्तव्यं। नमो वः पितरो रसाय अस्य मंत्रस्य पितृभ्यः स्वधाभ्यः ऊर्जं वहन्तीरमृतं घृतं पयः कीलालं परिश्रुतं स्वधास्थ तर्पयत मे पितॄन् अन्ते च प्रमादात् कुर्वतां कर्म प्रच्यवेताध्वरेषु यत्
स्मरणादेव तद्विष्णोः सम्पूर्णं स्यादिति श्रुतिः। अनेन श्लोकेन कर्मणः समाप्तिर्भवति। येन प्रीतो विष्णुः जायते। प्रमादात् प्रमादपूर्वकं कर्मणि द्रव्यमाध्यमेन मंत्रमाध्यमेन किंवा स्थानमाध्यमेन यत् किमपि स्खलनं जातं तस्य सम्पूर्णस्य समग्रस्य अकृतस्य पूर्तिर्भवति अनेन श्लोकेन। प्रमादात् पूर्वतां कर्म प्रत्यवेताध्वरेषु यत् स्मरणादेव तद्विष्णोः सम्पूर्णं स्यादिति श्रुतिः। विष्णुस्मरण मात्रेण कर्मणः सम्पूर्ति जायते। ओम विष्णवे नमः, ओम विष्णवे नमः, ओम विष्णवे नमः। अनेन प्रकारेण पितृयज्ञस्तु तर्पणम् अस्य सामान्यः परिचयः दत्तः।